ॐ श्रीपरमात्मने नमः। अथ श्रीविष्णुसहस्रनामस्तोत्रं। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः सन्तनमं पुनरेवाभ्यभासत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवा शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः। यं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषात् ततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां योऽव्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूते। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावन भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्थाणुर्भूताद्यनिधिरव्ययः शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभो शम्भुरादित्यः पुष्कराक्षो महासुनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभु। विश्वकर्मा मनस्त्वष्टा स्तविष्टः सविरो ध्रुवः। अग्राह्यः ससुतः कृष्णो लोहिताक्षा प्रतर्दनः। प्रभूतस्त्रिककुब्धामा पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभवः। अह संवर्तको व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। मृषा कपिरमेयात्मा सर्वयोगो विनिःसृतः। वसुर्वसुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिः स्रवा। अमृता शाश्वतः स्थाणुर्वरारोहो महातपः। सर्वगा सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षः कृतः कृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टश्चतुर्भुज। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांसो रमोघः शुचिरूर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सदां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विस्तृतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषासृग्वी वाचस्पतिरयोनिद निमिषो निमिषासृग्वी वाचस्पतिरुदारधि अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहा संवर्तको वहनीरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभो सत्कर्ता सत्कृता साधुर्जानुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः सृष्टकृच्छुचिः सिद्धार्थः सिद्धिसङ्कल्पः सिद्धिदा सिद्धिसाधनः वृषाहे वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः शुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसो नैकरूपः बृहद्रूपः शिवविष्टः प्रकाशनः ओजस्तेजोद्युतिधरा प्रकाशात्मा प्रतापनः निद्धास्पष्टाक्षरो मन्त्राश्चन्द्रासुरभास्करद्युतिः अमृतासुद्भवो भानुः ससुबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासन अदृश्यो व्यक्तरूपस्य सहस्रजितनन्दजित् इष्टो विसृष्टः सृष्टेष्टः शिखण्डीनंसो वृतः क्रोधः क्रोधकर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिर्दृष्टानामप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेव बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौर्यजनेश्वरः अनुकूलः सदावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् मरुद्धिरुद्धो वृद्धात्मा महोक्षो गरुणध्वजः अतुलो सरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीमान् समितिञ्जयः विच्छरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगमानमितासन उद्भवाच्छोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसाय व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धि परमस्पष्टः स्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विर्जो मार्गो नेयो नयोनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामय विश्वदक्षिणः विस्तारस्थापरस्थाणो प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विणः सदा अनिर्विष्णः सविष्टो भूर्धर्मयोपो महामखः नक्षत्रणेभिर्नक्षत्रे क्षमाक्षामा समीहन यज्ञेज्यो महेज्यस्य क्रतुः सत्रं सरां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रता सुमुखा सूक्ष्मः सुघोषा सुगदा सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वप्नः स्ववसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मे सरसक्षरमक्षरम् अविज्ञातः सहस्रासुरविधाता कृतलक्षणः गभस्तिने मे सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरबोधभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुषोत्तमः विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भोन्धिर्नन्तात्मा महोदिशयन्तकः अजो महार्हः स्वाभाव्यो जितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदिस्त्रदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेदास्वाङ्गोजितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामन भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुदण्ड्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिशामा सामगः सामा निर्वाणं वेशजं विसक् सन्न्यासकृच्छमासान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदः श्रेष्ठः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षा सङ्गासतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुर्नीसा शाश्वतस्थिरः भूषयो भूषणो भूतर्विशोकाशोकनासन अर्चिस्मानर्चिता कम्बो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमित विक्रमः कारणेमेनिः वीरः सौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्यव परविष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्य ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्माभिवर्धन ब्रह्मविद्ब्राह्मणो ब्रह्मि ब्रह्मज्ञो ब्राह्मणप्रिय महाक्रमो महाकर्म महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यास्तवप्रियस्तोत्रं स्तुतिस्तोतारिणिप्रियः पूर्णः पूरेता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुदेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमनोहरिः सद्गते सत्कृते सत्ता सद्भूते सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासा सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दृप्तो दृप्तो दुर्धरोथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः सतमूर्तिः सताननः एकोनैकः सवाकः किं यत्तर्पणमुनत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सल सुवर्णवर्णो हेमाङ्गो वराङ्गस्यन्दनाङ्गरी वीरः विस्माशून्यो घृताशीरचलशिला अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधयो धन्यः सत्यमेधाधराधरा तेजो वृषोदितिधरा सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रहो नेकशृङ्गो गदाग्रज चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् क्षमाव्रतो निवृत्तात्मा दुर्जयो दुरतक्रमः दुर्लभो दुर्गमो दुर्गा दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृताग्रमः उद्भवा सुन्दरा सुन्दो रत्नदाभासुलोचन अर्को वाजसना शृङ्गे जयन्ता सर्वविद्यै सुवर्णबिन्दुरक्षोभ्यः सर्वभागेश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृता सोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रता सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बरो स्वस्थः शाणूनान्द्रिणसूदनः सहस्रार्चे सप्तजिह्वा सप्तैरः सप्तवाहन अमूर्तिर्डनघोचिन्त्यो भयकृद्भयनाशन अणुर्बृहत्कसः स्थूलो गुणर्मण्यर्गुणो महान् आधृता स्वाधृता स्वास्यः प्राग्वंसो वंसवर्धन भारभृत्कथितो योगी योगी स सर्वकामद आश्रमः श्रमणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमितादमः अपराजिता सर्वसहोन्नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होरः प्रियकृत्कीर्तिवर्धनः विहाय सगचिर्ज्योतिर्सुरुचिर्हुद्भुग्भुम रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदोऽनेकजोगृजः अनिर्विष्णः स रामर्षि लोकाधिष्ठानमद्भुतः सनात् सनातनतमः कपिलः कपिरव्यय स्वस्तिदा स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्यूर्जितशासनः शब्दादिगा शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणासन्तो जीवनः पर्यवस्थितः अनन्तरूपनन्तश्रीर्जितमन्युर्भयापः चतुरस्रोगभीरात्मा विदुषो व्याधिसोरिसः अनादिर्भूर्भुवो लक्ष्मी सुबीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयोधातः पुष्पः स प्रजागरः ऊर्ध्वगा सत्पथाचारः प्रणतः प्रणमापणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनं तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतर्यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञभृद्यज्ञकृद्यज्ञ यज्ञभुग्यज्ञसाधन यज्ञान्कृद्यज्ञगुह्यामन्नमन्नारेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः सृष्टा क्षतीसा पापनासन शङ्खवर्णन्दकचक्रे सारङ्गधन्वागदाधर यथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध। ॐ नमः। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुयान्नित्यं यस्यापि प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रीह च मानव वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्योधन समृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्या सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामिह तत्प्रकीर्तयेत् यसा प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगोऽतिदिमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येतापन्नापदा दुर्गाण्यतरत्यासो पुरुषा पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते एवं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ते श्रीधृतिस्मृतिर्कीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यो सच्चन्द्रार्कनक्षत्रा कं दिशो भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगरक्षसं जगद्वसे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिं सत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहो क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषया पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्यय इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। ॐ तत्सदिति श्रीमहाभारते सहस्रायां संहितायां वैयासक्त्यामानुशासनिके पर्वणि भीष्मयोधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रं। हरिः ओम तत्सत्। हरिः ओम तत्सत्। हरिः ओम तत्सत्।